नमः सर्वेभ्यः। रघुवंशस्य 12 सर्गस्य अद्य 17 पाठः। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। आदौ 61 इत्यस्मात् श्लोकात् आरभ्य अग्रे विद्यमानान् 10 श्लोकान् पठामि। दृष्टा विचिन्वता तेन लङ्कायां राक्षसी वृता जानकी विषवल्लीभिः परीतेव महौषधिः तस्यै भर्तुरभिज्ञानम् अङ्गुलीयं ददौ कपिः प्रत्युद्गतमिवानुष्णैः तदानन्दाश्रुबिन्दुभिः निर्वाप्य प्रियसन्देशैः सीतामक्षवधोद्धतः स ददाह पुरीं लङ्कां क्षणसोढारिनिग्रहः प्रत्यभिज्ञानरत्नं च रामायादर्शयत्कृती हृदयं स्वयमायातं वैदेह्या इव मूर्तिमत् सप्रापहृदयन्यस्तमणिस्पर्शनिमीलितः अपयोधरसंसर्गां प्रियालिङ्गननिर्वृतिम् श्रुत्वा रामः प्रियोदन्तं मेने तत्सङ्गमोत्सुकः महार्णवपरिक्षेपं लङ्कायाः परिखालघुम् स प्रतस्थेरिनाशाय हरिसैन्यैरनुद्रुतः न केवलं भुवः पृष्ठे व्योम्नि सम्बाधवर्तिभिः निविष्टमुदधे कूले तं प्रपेदे विभीषणः स्नेहाद्राक्षसलक्ष्म्येव बुद्धिमाविश्य चोदितः तस्मै निशाचरैश्वर्यं प्रतिशुश्राव राघवः काले खलु समारब्धाः फलं बध्नन्ति नीतयः ससेतुं बन्धयामास प्लवगैर्लवणाम्भसि रसातलादिवोन्मग्नं शेषं स्वप्नाय शार्ङ्गिणः। पूर्वस्मिन् कथाभागे मारुतिः सागरं तीर्णः इत्युक्ते सीतायाः अन्वेषणार्थं यदा सम्पातेः सकाशात् सः रावणेन सीता अपहृता अस्ति इति वार्तां श्रुतवान् तदा सीतया सह मेलितुं सः समुद्रम् उत्तीर्य लङ्कां प्राविशत्। एतावान् कथाभागः अस्माभिः अधीतः अस्ति। अद्य अग्रे सरामः। रघुवंशस्य 12 सर्गस्य 61तमः श्लोकः। दृष्टा विचिन्वता तेन लङ्कायां राक्षसी वृता जानकी विषवल्लीभिः परीतेव महौषधिः। Very beautiful shloka. The second line I think most of you would have already understood. इदानीं लङ्कां प्रविश्य तत्र अशोकवने मारुतिः सीतां दृष्टवान् इति अत्र आशयः अस्ति। दृष्टा विचिन्वता तेन लङ्कायां राक्षसी वृता जानकी विषवल्लीभिः परीतेव महौषधिः। अत्र क्रियापदं नास्ति परन्तु क्रियापदसदृशं कृदन्तं क्त प्रत्ययान्तं दृष्टा अवलोकिता ईक्षिता अदृश्यत इति अर्थः। केन दृष्टा इत्युक्ते कः कर्ता सः हनुमान् आञ्जनेयः मारुतिः तेन दृष्टा। अन्यः अपि कश्चन शब्दः तत्र विशेषणरूपेण प्रयुज्यते तेन विचिन्वता विचिनोति इत्युक्ते अन्वेषणं करोति। वि उपसर्गपूर्वकः स्वादिगणस्य छि इति धातुः चिनोति इत्युक्ते टु पिक् विचिनोति इत्युक्ते अन्वेषणं करोति। अतः तेन विचिन्वता सा दृष्टा। अत्र कर्तृपदं तृतीयैकवचने कर्मणि प्रयोगः अस्ति। सः विचिन्वन् ताम् अपश्यत्
इति कर्तरि प्रयोगः। तेन इत्युक्ते हनुमता विचिन्वता सा दृष्टा। सा इत्युक्ते का? तत्र शब्दः अस्ति जानकी। कर्मपदमस्ति, अतः कर्मणि प्रयोगे प्रथमैकवचने जानकी तेन विचिन्वता दृष्टा इत्युक्ते अन्वेषणं कुर्वन् हनुमान् सीतां दृष्टवान् इति आशयः। कीदृशी अयं सीता? राक्षसी वृता, सर्वाभिः राक्षसीभिः आवृता। तृतीया तत्पुरुषः अस्ति। वृत वृ आवरणे इत्यस्मात् धातोः क्त प्रत्यये कृते आवरणं कृतम् अस्ति, कवर्ड फ्रॉम ऑल द साइड्स इति अर्थः। सीतां परितः सर्वत्र राक्षस्यः अदृश्यन्त, राक्षस्यः आसन् इति आशयः। तेन राक्षसी वृता जानकी दृष्टा। कुत्र दृष्टा? लङ्कायां, रावणस्य नगर्यां, रावणपुर्यां। तेन विचिन्वता राक्षसी वृता जानकी दृष्टा इति आशयः। अयमेव कथाभागः। इदानीं कालिदासस्य उपमां प्रतिभां पश्यामः। कीदृशी इयं जानकी? विषवल्लीभिः परिता महौषधिः इव। A medicinal, extremely useful plant, if that is surrounded by all the poisonous trees, poisonous creepers, how would that appear? तथैव राक्षसीभिः परिवृता सीता तेन दृष्टा। महौषधिः इत्युक्ते महती ओषधिः, संजीवनी, the one that gives life, संजीवनी इति अर्थः। महती ओषधिः इत्यत्र समासः कथं भवति? महती इत्यस्य आदौ पुंवद्भावः भवति, सो महत्, महत् इत्यस्य महा इति परिवर्तनं भवति। पूर्वस्मिन् वर्गे अपि मया अयं विषयः उक्तः आसीत्। यत्र यत्र कर्मधारयसमासः अस्ति तत्र महत् इति शब्दस्य त्रिषु अपि लिङ्गेषु महा इति आदेशः भवति। महाञ्च असौ राजा इति महाराजः, महती च असौ नदी इति महानदी, महत् च अधः भाष्यम् इज अगेन महाभाष्यम्। सर्वत्र महा इति परिवर्तनं भवति। अतः महा प्लस औषधिः महौषधिः संजीवनी लता इति आशयः। एतादृशी महौषधिः विषवल्लीभिः परिता। विषवल्ली, विषयुक्तावल्ली, मध्यमपदलोपि कर्मधारयसमासः। देवपूजकः ब्राह्मणः, शाकप्रियः पार्थिवः इत्येतानि अन्यानि उदाहरणानि। विषयुक्तावल्ली, वल्ली इत्युक्ते लता, विषयुक्ता इत्युक्ते विषेण युक्ता, विषेण सह विद्यमाना। विषम इत्यस्य समानार्थकः शब्दः गरलं, पॉइजन। युक्ता इति युजधातोः क्त प्रत्ययान्तं रूपं। विषेण सह, विषेण युक्ता लता। संजीवनीम् इत्युक्ते तादृशीं लतां परितः सर्वत्र विषलताः सन्ति चेत् कथं दृश्यं भवेत्? तादृशम् एव दृश्यं हनुमता दृष्टं। मध्ये संजीवनी सदृशी सीता आसीत्, तां परितः विषवल्ली सदृश्यः राक्षस्यः आसन्। So this is a classic example of उपमालङ्कार। इति सर्वं हनुमान् दृष्टवान् इति अत्र अस्य श्लोकस्य आशयः। अन्वयं पश्यामः। विचिन्वता तेन लङ्कायां राक्षसी वृता जानकी विषवल्लीभिः परिता महौषधिः इव दृष्टा। सीतायाः अन्वेषणं पूर्वता हनुमता लङ्कायां राक्षसीभिः परिवेष्टिता सीता तथैव दृष्टा, यथा संजीवनी विषलताभिः परितः दृश्येत। पुस्तके दत्तः अर्थः। हनुमान् लङ्कायां सीताम् अन्विषन् राक्षसीभिः परिवृतां विषवल्लीभिः वेष्टितां संजीवनी लताम् इव स्थितां तां ददर्श, अपश्यत् इति अर्थः।
रघुवंशस्य 12 सर्गस्य 62तमः श्लोकः। तस्यै भर्तुरभिज्ञानम् अङ्गुलीयं ददौ कपिः प्रत्युद्गतमिवानुष्णैस्तदानन्दाश्रुबिन्दुभिः। इदानीं सीतया सह मिलित्वा हनुमान् तस्यै रामस्य चिह्नं, रामेण एकम् अङ्गुलीयम्, अ फिंगर रिंग दत्तम् आसीत्। अहं रामस्य पक्षतः आगतवान् अस्मि इति तत्र स्पष्टीकर्तुं हनुमान् तत् अङ्गुलीयं सीतायै ददाति इति अत्र आशयः। तस्यै भर्तुः अभिज्ञानम् अङ्गुलीयं ददौ कपिः प्रत्युद्गतम् इव अनुष्णैः तदा आनन्दाश्रुबिन्दुभिः. The first line should be almost clear. Second line requires a little bit of explanation. तत्र उत्प्रेक्षा अलङ्कारः अस्ति, पश्यामः. आदौ क्रियापदं ददौ, अयच्छत्. दा इति धातोः परस्मैपदस्य लिट् लकारस्य प्रथमपुरुषैकवचनं. कः ददौ? कपिः, हनुमान् ददौ. कस्यै ददौ? तस्यै, सीतायै ददौ. किं ददौ? अङ्गुलीयम्, ऊर्मिका, अ फिंगर रिंग, अङ्गुलीभूषणम्, अङ्गुलीयं ददौ. अङ्गुलीयम् इति शब्दः कथं सिद्ध्यति? छ इति प्रत्ययः अस्ति, अङ्गुल्यां भवम्, one which is typically worn in a finger. अङ्गुल्यां भवम् अङ्गुलीयम् इति छ प्रत्ययेन अयं शब्दः सिद्ध्यति. कीदृशम् इदम् अङ्गुलीयम्? The remaining part of the first line, भर्तुः अभिज्ञानम्. अभिज्ञानम्, some kind of proof or some kind of indicator, a चिह्नम्. कस्य चिह्नं? भर्तुः, स्वामिनः, पत्युः पक्षतः प्राप्तं चिह्नम्. अभिज्ञायते अनेन. अभिज्ञायते इत्युक्ते अवगम्यते, बुध्यते. अभिज्ञायते अनेन, तत् अभिज्ञानं रामस्य अवगमनस्य साधनम्. अहं रामेण प्रेषितः अस्मि इत्यस्य किञ्चित् ज्ञापकवस्तु. अतः हनुमान् सीतायै अहं रामेण प्रेषितः अस्मि इति दर्शयितुम्, इति ज्ञापयितुम् एकम् अङ्गुलीयं दत्तवान् इति आशयः. कपिः तस्यै भर्तुः अभिज्ञानम् अङ्गुलीयं ददौ इति मुख्यः कथाभागः अस्ति. इदानीं द्वितीयायां पङ्क्तौ तस्य अङ्गुलीयस्य वर्णनं कथं कृतमस्ति इति पश्यामः. अङ्गुलीयं मन्ये कीदृशम् अभवत्? So this manye means it was appearing as if. प्रत्यक्षरूपेण तादृशम् अभवत् इति न, परन्तु यथा किञ्चित् घटितं तत् दृष्ट्वा तथैव अभवत् इति अहं चिन्तयामि. अहम् इत्युक्ते कविः, अहं चिन्तयामि इति आशयः. So anytime when you are comparing one situation with another situation by saying aham manye, I assume that one thing is very similar to another, तत्र उत्प्रेक्षा अलङ्कारः अस्ति. अतः अङ्गुलीयं कीदृशम् अभवत्? अनुष्णैः तदानन्दाश्रुभिः प्रत्युद्गतम् इव अभवत्. Entire second line we have just rearranged. अनुष्णैः तदानन्दाश्रुभिः pratyudgatam iva. Let me explain the meaning in one line and then we will go with word by word meaning. On looking at that ring, Sita started crying happily, anandashru. And with these tears of joy, that Anguliyaka got its welcome in its own way. So Sita welcomed that particular ring by doing the abhishek of ashru on that Anguliya. इति अत्र कालिदासस्य चिन्तनम् अस्ति. पश्यामः. अनुष्णैः, न उष्णैः इत्युक्ते अनुष्णैः इत्युक्ते शीतैः, शीतलैः. तदानन्दाश्रुबिन्दुभिः, सम्पूर्णः समासः अस्ति. तद् आनन्दाश्रुबिन्दवः. तद् इत्युक्ते तस्याः, समस्तपदमस्ति.
तस्याः आनन्दाश्रुबिन्दवः, आनन्दाश्रूणां बिन्दवः, आनन्दस्य अश्रूणि तानि आनन्दाश्रूणि, आनन्दाश्रूणां बिन्दवः ते आनन्दाश्रुबिन्दवः, तस्याः आनन्दाश्रुबिन्दवः ते तदानन्दाश्रुबिन्दवः। कीदृशः एते बिन्दवः? अनुष्णाः तदानन्दाश्रुबिन्दवः। अनुष्णाः किमर्थम्? आनन्दस्य अश्रूणि शीतलानि सन्ति. We have seen this earlier also. शोकोष्णैः पार्थिवाश्रुभिः. So the shokasya ashruni, we have used the word ushnaihi over there. Now it is exactly the reverse. Anushnaihi tadanandashrubindubhihi. आनन्दस्य अश्रूणि शीतलानि सन्ति, दुःखस्य अश्रूणि उष्णानि सन्ति, अतः अनुष्णैः इति विशेषणरूपेण अत्र शब्दः प्रयुक्तः। अङ्गुलीयं दृष्ट्वा सीतायाः नेत्राभ्याम् आनन्दाश्रूणि आगतानि इति सर्वम् अत्र आशयः अस्ति। एतैः आनन्दाश्रुभिः किम् अभवत् इति चेत् प्रत्युद्गतम् इव। प्रत्युद्गतम् इत्युक्ते आदरपूर्वकं स्वागतं जातम् इति आशयः। The word pratyudgata is derived by prati उपसर्गपूर्वकः उद उपसर्गपूर्वकः गम धातुः तत्र क्त प्रत्ययः। लट् लकारस्य रूपं भवति प्रत्युद्गच्छति इत्युक्ते आदररूपेण स्वागतं करोति। भरतः रामं प्रत्युद्गच्छति इत्युक्ते भरतः आदररूपेण रामस्य स्वागतं करोति, आसनाद् उत्तिष्ठति and so on. कर्मणि प्रयोगे क्त प्रत्ययस्य प्रयोगं कुर्मश्चेत् किं भवति? भरतेन रामः प्रत्युद्गतः, भरतद्वारा रामस्य आदरपूर्वकं स्वागतं कृतम् इति आशयः। अयमेव प्रत्युद्गत इति शब्दः अत्र प्रयुक्तः अस्ति। किं प्रत्युद्गतम्? अंगुलीयं प्रत्युद्गतम्. इट इज द कर्मपद, therefore प्रथमायां। केन प्रत्युद्गतम्? हु इज द कर्ता ऑफ द स्वागत? आनन्दाश्रूणि। आनन्दाश्रूणि अंगुलीयकं प्रत्युद्गच्छन्ति। in the कर्मणि प्रयोग आनन्दाश्रुभिः अंगुलीयम. You can say anguliyam or you can say anguliyakam. The shloka has anguliya. Anguliyaka is also in the same meaning. So anandashrubhihi anguliyam pratyudgatam iva. Now obviously with the ashrus you cannot do an actual swagata. Parantu atra ashrubhihi swagatam iva krutam. As if welcome was done. इति अत्र कालिदासस्य आशयः अस्ति। अतः अत्र उत्प्रेक्षालङ्कारः as if इति अत्र प्रयुज्यते, तत्र उत्प्रेक्षालङ्कारः अस्ति। सीतायाः आनन्दाश्रुभिः मन्ये, I suppose, लट् लकारस्य उत्तमपुरुषस्य एकवचनम् अस्ति। अहं मन्ये इत्युक्ते कविः मन्यते। कवि is speaking in the first person. अहं मन्ये अंगुलीयस्य सीतायाः आनन्दाश्रुभिः स्वागतम् इव अभवत्। अनुष्णैः तदानन्दाश्रुभिः प्रत्युद्गतम् इव तद् अंगुलीयम् इति आशयः। अन्वयं पश्यामः। कपिः तस्यै भर्तुः अभिज्ञानम् अंगुलीयं ददौ। First line is taken separately. अनुष्णैः तदानन्दाश्रुभिः तत् प्रत्युद्गतम् इव. We add an extra verb abhavat to complete the sentence. अर्थः हनुमान् सीतायै पत्युः चिह्नस्वरूपेण ऊर्मिकां, फिंगर रिंग, ऊर्मिकां दत्तवान्। तां दृष्ट्वा सीतायाः नेत्राभ्याम् आनन्दाश्रूणि सञ्जातानि। यैः अहं मन्ये तस्याः ऊर्मिकायाः अंगुलीयस्य स्वागतम् इव अभवत्। पुस्तके दत्तः अर्थः हनुमान् रामेण दत्तम् अंगुलीयकं तस्यै प्रत्यभिज्ञानाय. The book has used the word प्रत्यभिज्ञान. कः अर्थः?
avagamanam iti artha. Technically, Kalidasa uses the word pratyabhijnana in one of the like 2 or 3 shlokas later. When Hanuman returns back and he gives the money given by Sita to Rama, at that time Kalidasa uses a word similar to this. Let me check if it's the same word. Pratyabhijnana ratnam is what Kalidasa uses. Pratyabhijnana means reverse acknowledgement. So Rama gave a sign or a chinnam to Sita, and Sita gave a different or a return chinna to Rama. So pratyabhijnana iti artha, some kind of acknowledgement, some kind of proof that I have come from that paksha iti. Hanuman Ramena dattam anguliyakam tasyai pratyabhijnanaya avagamanaya dattavan taddarshanena Sita आनंद बाष्पाणि मुमोच इति आशयः. महोदय अत्र मन्ये इति श्लोके नास्ति खलु, like so you are just saying the for utpreksha you're saying it's manye. So anytime you want to give a meaning of utpreksha, you typically should use one of the some words like iva or manye or iti bhasate, iti drishyate. These are typical phrases that you should use when you want to explain utpreksha in simple words. Now, because he has used the word iva, I used a different word called manye. That's it. Okay, iva is not necessarily upama always. No, iva is either upama or it is utpreksha. And Mahoday, this abhijnanam is it like a visheshanam for anguliyam or it's just separate? Yes. No, it's a visheshanam for it's written. One second, where did I go? Avagamanasya sadhanam abhijnayate anena. It is karane lut. So avagamanasya sadhanam kim sadhanam anguliyam. Visheshana visheshya bhavah asti. In this word tadanandashru bindubhihi, why can't we split it as tada anandashru bindubhihi instead of doing That you samasa over can there? split it like that also. Book gives a samasa, so I gave a samasa. You can give tada anandashru bindubhihi also. Maybe there are some commentaries who give that. I don't know. I think your book gives tasyaha and Malinatha gives tasyaha, so I just gave him the same. It's possible, yes. रघुवंशस्य द्वादशस्य सर्गस्य 63तमः श्लोकः निर्वाप्य प्रियसन्देशैः सीतामक्षवधोद्धतः सददाह पुरीं लङ्कां क्षणसोढारिनिग्रहः. सरलः श्लोकः. सः लङ्कां ददाह. हि इत्युक्ते हनुमान् burned the लङ्का इति अत्र श्लोकस्य आशयः अस्ति. निर्वाप्य प्रियसन्देशैः सीताम् अक्षवध उद्धतः. स इत्युक्ते सः ददाह पुरीं लङ्कां क्षणसोढ अरिनिग्रहः. This is 4 words. क्षण सोढ अरि निग्रहः. पश्यामः. सर्वप्रथमं क्रियापदं ददाह. भस्मीकृतवान्, ज्वालयितवान्, दहनं कृतवान्, अदहत् इति अर्थः. दह इति भ्वादिगणस्य धातुः अस्ति. तस्य लिट् लकारस्य प्रथमपुरुषस्य एकवचनं ददाह, भस्मीकृतवान्, अदहत् इति आशयः. कः? सः इत्युक्ते हनुमान्. कीदृशः अयं हनुमान्? अत्र विशेषणद्वयं दत्तमस्ति. बोथ वेरी इन्वॉल्व्ड विशेषणास्. अक्षवधोद्धतः एकं विशेषणं, क्षणसोढारिनिग्रहः इति अपरं विशेषणं. क्रमेण पश्यामः. अतः कीदृशः अयं हनुमान्? अक्षवधोद्धतः. अक्षः इति रावणस्य कश्चन पुत्रः आसीत्. हनुमान् सीतया सह मेलनात् अनन्तरम् एनं रावणपुत्रम् अक्षं हतवान्. अक्षस्य वधं कृत्वा सः उद्धतः. उद्धतः इति शब्दस्य बहवः अर्थाः सन्ति. गर्वितः, अविनीतः, उत्तेजितः, उद्दीपितः. अस्मिन् सन्दर्भे एक्साइटेड, उत्तेजितः, उद्दीपितः. His energy, power had all come out.
So now he is pretty much ready to do further destruction. एतादृशः अर्थः अत्र स्वीक्रियते. अक्षं हत्वा सः उद्धतः जातः इति आशयः. समासविग्रहः कीदृशः? अक्षस्य वधः अक्षवधः अक्षवधेन उद्धतः. तृतीया तत्पुरुषः अक्षवधोद्धतः. उद्धत इत्यत्र हन इति धातुः अस्ति. उद् प्लस हत. हत इत्युक्ते किल्ड. उद् प्लस हत उद्धत इत्युक्ते गर्वितः इति एकः अर्थः. उद्दीपितः उत्तेजितः इति अपरः अर्थः. सः एव अर्थः अत्र स्वीक्रियते. अतः अक्षस्य वधं कृत्वा उत्तेजितः जातः एतादृशः हनुमान् मारुतिः इति प्रथमं विशेषणम्. अक्षवधोद्धतः सः ददाह. द्वितीयं विशेषणं पुनः कीदृशः सः? क्षणसोढारिनिग्रहः. क्षण सोढ अरिनिग्रहः. चत्वारि पदानि सन्ति. कः कथाभागः अस्ति? सो लेट मी एक्सप्लेन द बैकग्राउंड एंड देन वी विल गो विद द प्रतिपदम. हनुमान् अक्षं हतवान् इत्युक्ते हनुमता अक्षस्य घातः कृतः इति ज्ञात्वा संतप्तः रावणपुत्रः इन्द्रजित् मेघनादः हनुमन्तं प्रति ब्रह्मास्त्रं न्यक्षिपत्. एतेन ब्रह्मास्त्रेण सः तं हनुमन्तं बबन्ध. He tied Hanuman with his ब्रह्मास्त्र. हनुमान एकं क्षणं यावत् तं बंधनम असहत. Hanumana respected that Brahmastra, stayed in that particular bandhana for a moment or two. Tadanantaram tasmad bandhanat saha muktaha jataha iti katha bhagah asti. So this whole thing is captured by Kalidasa in this word kshana sodhari nigraha. As I mentioned, क्षण सोढ़ अरि निग्रह इति पदचतुष्टयम्. प्रथमं पदम् अरिः इति पश्यामः. अरिः इत्युक्ते शत्रुः रिपुः. अस्मिन् सन्दर्भे रावणपुत्रः मेघनादः इन्द्रजित् इति अरिः इति शब्देन गृह्यते. निग्रहः. निग्रहः बन्धनम् इति अर्थः. नियमेन ग्रहणम् इति अर्थः. So nigraha word is used in many cases. Yama, niyama, nigraha, that is also one possible meaning. Asmin sandarbhe astrena bandhanam krutam, that is called nigraha. So arinigraha ityukte arina krutaha nigraha or arehe nigraha shatroho bandhanam indrajita krutam brahmastra bandhanam iti arinigraha ityasya arthaha. इदानीं क्षणसोढ. सोढम इति सह इति धातोः क्त प्रत्ययान्तरूपम्. यस्य सहनं कृतं. सो इट इज अ कर्मणि क्त. यस्य सहनं कृतं तत् सोढम. जस्ट लाइक द वे यस्य पठनं कृतं तत् पठितं, यस्य भोजनं कृतं तद् भुक्तं, तथैव यस्य सहनं कृतं, द वन दैट इज टॉलरेटेड, तत् सोढम. कर्मणिक्त प्रत्ययः अस्ति. अत्र कस्य सहनं कृतम्? अस्त्रेण कृतस्य बन्धनस्य सहनं कृतम्. अतः हनुमान बन्धनम् असहत और हनुमता बन्धनं सोढम् इति वाक्यप्रयोगः. कियन्तं कालं यावत्? क्षणं सोढम्. द्वितीया तत्पुरुषः अस्ति. एकं क्षणं यावत् तेन तद् बन्धनम् असह्यत. अतः क्षणसोढम्. अत्र अस्मिन् सन्दर्भे बन्धनम् इत्यस्य कृते अरिनिग्रहः इति शब्दः अस्ति. अरेः निग्रहः. अतः क्षणसोढः अरिनिग्रहः. अरिनिग्रहः एकं क्षणं यावत् तेन सोढः इति अर्थः. क्षणं सोढः क्षणसोढः. दिस इज द्वितीया तत्पुरुष. अरेः निग्रहः अरिनिग्रहः. This is Shashti Tatpurushah. Kshanasodhaha is Visheshana of Arinigraha, and the final samasa is Bahuvrihi because it has to represent Hanumana. So Kshanasodhaha Arinigraha Yena Saha.
Hanuman who tolerated the bandhana of enemy for a moment. Kshanasodhaha arinigrahaha yena saha kshanasodhariनिग्रहः येन एकं क्षणं यावत् शत्रोः बन्धनं सोढं सः हनुमान्. इदानीं प्रश्नः, किमर्थं हनुमता एकं क्षणं यावत् इदं बन्धनम् असह्यत इति चेत् तत्र व्याख्यानेषु अस्य स्पष्टीकरणम् इत्थं दीयते, रावणस्य दर्शनं भवेत् इति हेतुना. So when Hanuman was tired, he got a moment or two to stand over there, look here and there, probably look at how the Lanka looks like, how the palace looks like, Ravanaha kaha, saha kidrishaha drishyate, saha kiyan shaktiman, Indrajit kidrishaha, tasya sakashe kaha kaha shaktayah santi, iti sarvam jnatum Hanumatah krute ekah kshanah avashyakah asit. अतः सः एकं क्षणं यावत् तत्र बन्धनम् असहत इति व्याख्यानेषु केषुचन मल्लिनाथेन नोक्तं, परन्तु अन्यैः कैश्चित् व्याख्यानैः एतादृशं स्पष्टीकरणम् अत्र दत्तम् अस्ति. अनेन प्रकारेण हनुमतः अत्र विशेषणद्वयम् अक्षवधोद्धतः तथा च क्षणसोढारिनिग्रहः एतादृशः सः हनुमान् ददाह. किं ददाह? लंकां पुरीं ददाह. पुरी इत्युक्ते नगरी, लंका इत्याख्यायाः नगर्याः सः दहनं कृतवान्. कदा दहनं कृतवान्? प्रियसन्देशैः सीतां निर्वाप्य. He went to Sita, he gave that Anguliyakam and so on. He said that I'll go give the message to Rama and Rama will come and kill Ravana and will take you back. So he made some happy statements, some optimistic statements. Priya sandeshaihi, priyaha sandeshaha, priya vachanani. Those kind of statements which will give some kind of confidence to Sita. तादृशैः सन्देशैः नो चेत् प्रियस्य सन्देशैः, रामेण द्वारा प्रेषितः सन्देशः अहम् अवश्यम् आगमिष्यामि, एतादृशः सन्देशः उभयतः वक्तुं शक्यते. प्रियैः सन्देशैः नो चेत् प्रियस्य सन्देशैः सः सीतां निर्वाप्य इत्युक्ते सुखयित्वा, तस्याः सान्त्वनां कृत्वा, तस्यै धीरं दत्वा. निर्वाप्य इत्यत्र णिच् प्रत्ययः अस्ति, निर उपसर्गपूर्वकः वप धातुः णिच् प्रत्ययस्य ल्यबन्तमस्ति. निर्वापयति इत्युक्ते सुखयति. हनुमान् सीतां प्रति रामस्य सन्देशम् उक्त्वा, तस्यै धीरं दत्वा, तस्याः सान्त्वनां कृत्वा, अनन्तरं किं किम् अकरोत्? अक्षस्य वधम् अकरोत्. तदनन्तरं च इन्द्रजिताकृतं बन्धनम् एकं क्षणं यावत् ससाह इति आशयः. अन्वयं पश्यामः. सः प्रियसन्देशैः सीतां निर्वाप्य अक्षवधोद्धतः क्षणसोढा, टाइपिंग मिस्टेक, क्षणसोढारिनिग्रहः सन् पुरीं लंकां ददाह. अर्थः, हनुमान् रामस्य सन्देशेन सीतां सुखयित्वा रावणपुत्रस्य अक्षस्य वधेन उत्तेजितः भूत्वा इन्द्रजितः, षष्ठी एकवचनम्, इन्द्रजित् इति तकारान्तः शब्दः अस्ति, इन्द्रजितः अस्त्रेण प्राप्ते बन्धने एकं क्षणं स्थित्वा ततः लंकाम् अदहत्. पुस्तके दत्तः अर्थः, हनुमान् रामसन्देशवाक्यैः सीतां सान्त्वयित्वा रावणकुमारम् अक्षं हत्वा इन्द्रजित् प्रयुक्तेन ब्रह्मास्त्रबन्धेन क्षणमात्रं निगृहीतः इव स्थित्वा पश्चात् लंकां भस्मसात् अकरोत् इति आशयः.
रघुवंशस्य 12 सर्गस्य 64तमः श्लोकः। प्रत्यभिज्ञानरत्नं च रामायादर्शयत् कृति हृदयं स्वयमायातं वैदेह्या इव मूर्तिमत्। इदानीं लङ्कायाः दाहं कृत्वा हनुमान् प्रत्यागतवान्। प्रत्यागम्य सः सीतया दत्तं चिह्नम् एकं रत्नम् आसीत्, तत् चिह्नं सः रामाय अददात् इति आशयः। प्रत्यभिज्ञानरत्नं च रामाय अदर्शयत् कृतिः हृदयं स्वयम् आयातं वैदेह्याः इव मूर्तिमत्। किं क्रियापदम्? अदर्शयत्, दर्शितवान्। दृश इति धातोः निजन्तमस्ति, अपश्यत् इति न, अदर्शयत्। निजन्तस्य लङ्लकारस्य प्रथमपुरुषे एकवचनम् अदर्शयत्। कः अदर्शयत्? There is a very unusual word used as the karta over here. Kruti. कृतिन् इति नकारान्त नो चेत् इन्नन्त उभयथा उच्यते। नकारान्तः पुल्लिङ्गः शब्दः शशिन् करिन् दण्डिन् एवमेव कृतिन्। कः अर्थः? कृतम् अस्य अस्ति। कृतम् इत्युक्ते शुभं कार्यं, प्रशस्तं कर्म। कृतम् अस्य अस्ति, the one who has done an unbelievably great task or achieved something extraordinary. तादृशं प्रशस्तं कर्म इत्युक्ते कृतं यस्य अस्ति। अस्मिन् अर्थे कृत इति शब्दात् तद्धितसंज्ञकः इन इति प्रत्ययः विधीयते। दण्डः अस्य अस्ति, दण्डिन्। तथैव कृतम् अस्य अस्ति, सः कृति इति प्रथमैकवचनं, कृतिन् इति प्रातिपदिकं। हनुमान् आञ्जनेयः मारुतिः इति अर्थः। अयं कृति अदर्शयत्। कस्मै अदर्शयत्? रामाय। रामाय अदर्शयत्। सम्प्रदानत्वात् चतुर्थी अस्ति। किम् अदर्शयत्? प्रत्यभिज्ञानरत्नम्। So abhijnana is some kind of indication. Pratyabhijnanam reverse indication. Ramena adau anguliyam sitayai dattam idanim tasya acknowledgement prati avagamanam prati chihnam tat pratyabhijnanam. So that abhijnanam was anguliyam, this pratyabhijnanam is ratnam. So prati upasarga purvaka abhi upasarga purvaka ज्ञा इति धातोः करणे ल्युट् अस्ति। टाइपिंग मिस्टेक, इट्स नॉट कर्मणि, करणे ल्युट्। प्रत्यभिज्ञानम रत्नम, a ratna which acted as a reverse acknowledgement. tat ratnam yat prati avagamanasya sadhanam asit, tad ratnam सीतया रामस्य कृते स्वस्य चिह्नरूपेण दत्तम् आसीत्। एतादृशं रत्नं हनुमान् रामाय अददात् नो चेत् अदर्शयत् इति आशयः। कृति रामाय प्रत्यभिज्ञानरत्नम् अदर्शयत्। Now there is one more utpreksha. Kalidasa used utpreksha when he was describing the story that Hanumana gave Rama's chinha to Sita. He uses another utpreksha to discuss the reverse part of the story. Hanuman now gives Sita's chinha to Rama. Hanumata darshitam ratnam katham bhasate sma, how it was appearing. वैदेह्याः हृदयं स्वयं मूर्तिमत् आयातम्. Her heart itself was given to Rama in form of a physical object called Ratna. वैदेह्याः सीतायाः हृदयम् इत्युक्ते चित्तं, स्वयं इति अव्ययम् अस्ति, आत्मना on its own. The chittam, the mind, heart of Sita has come, ayatam, agatam iti arthaha. Svaideyaha ityukte Sitayaha hridayam swayameva atmana on its own came to Rama in the form of, now hridaya or mind is a concept, parantu
in form of a physical object called Ratna. So Murtimat. Murtihi asya asti. Murtihi ityukte physical existence. Parthivam. Parthiva means prithivyaha nirmitam. Something that is made of earthly materials. So Murtihi asya asti. Tat hrudayam मूर्ति रूपेण इत्युक्ते पार्थिव रूपेण इत्युक्ते चिन्ह रूपेण आगतम इव इति रामः मन्यते or अमन्यत. Now technically heart cannot come as a physical object like Ratna, so this is not any kind of direct explanation. It is utpreksha. One thing appears as if it is another, or you can think of another by looking at the first. चित्तं पार्थिव रूपेण आगतम् इत्युक्ते सीतायाः मनः एव अत्र रत्नस्य रूपेण आगतम्. हृदयं स्वयं मूर्तिमत् आयातम् इव. सीतायाः हृदयमेव रत्नस्य स्वरूपेण आगतम् आसीत् इति भासते स्म. So as I mentioned, iva, manye, bhasate, drishyate, these are the words that you use for describing utpreksha. So anvaya. Kruti ityukte Hanuman. Kruti Ramaya. Now we include the utpreksha right in the same statement along with the word iva. In the description we are going to use the word manye, but here in the shloka we will use the word iva. So krutihi Ramaya वैदेह्याः हृदयं स्वयं मूर्तिमत् आयातम् इव प्रत्यभिज्ञान रत्नम् अदर्शयत्. येन उत्कृष्टं कार्यं कृतं सः हनुमान् रामाय सीतायाः सकाशात् प्राप्तं रत्नम् अदर्शयत्. तद् रत्नं मन्ये सीतायाः हृदयं स्वयमेव प्रत्यक्ष रूपेण आगतम् आसीत्. पुस्तके दत्तः अर्थः कृतकृत्यः हनुमान् सीतया प्रत्यभिज्ञानाय दत्तं तस्याः मूर्तिमत् हृदयमिव च स्थितं शिरोभूषणम्. So Ratna, there is no direct reference in the shloka that it is Shirobhushana, but your book gives some additional information. Shirobhushanam, typing mistake, Shirobhushanam Ramaya adarshayat iti ashayah. रघुवंशस्य 12 सर्गस्य 65तमः श्लोकः. सप्रापहृदयन्यस्तमणिस्पर्शनिमीलितः अपयोधर संसर्गां प्रियालिङ्गननिर्वृतिम्. रामस्य मनसि कीदृशाः भावाः उदपद्यन्त इति अत्र अस्मिन् श्लोके कालिदासेन वर्णनं कृतमस्ति. सः प्राप हृदयन्यस्तमणिस्पर्शनिमीलितः अपयोधर. It is not apaya and udhara. अपयोधर संसर्गात् प्रिय आलिंगन निर्वृतिम्. मुख्यं वाक्यं सः प्राप. प्र उपसर्ग पूर्वकः आप इति धातुः तस्य लेट् लकारस्य रूपमस्ति. प्राप्तवान्, लब्धवान्. सः इत्युक्ते रामः लब्धवान्. किं लब्धवान् तदनन्तरं पश्यामः. परन्तु तस्मात् पूर्वं रामस्य विशेषणं कथम् अत्र प्रयुक्तमस्ति तत् पश्यामः. कीदृशः रामः. एव्रिथिंग एल्स इन द फर्स्ट लाइन. हृदयन्यस्तमणिस्पर्शनिमीलितः. वेरी गुड वर्ड फॉर प्रैक्टिसिंग योर समासास. हृदयन्यस्त, हृदये न्यस्तः. न्यस्त इत्युक्ते निहितः, संस्थापितः, धृतः. So he took that pearl money and kept it closer to his heart. नि उपसर्ग पूर्वकः अस इति धातुः क्षेपणे to throw. अस्य त प्रत्ययान्त रूपं न्यस्त, संस्थापित. कुत्र. हृदये. अतः हृदयन्यस्तः अयं मणिः. विशेषण पूर्वपद कर्मधारयः. हृदयन्यस्तः च असौ मणिः इत्युक्ते सः मणिः
यः हृदयस्य समीपे धृतः आसीत्। मणिः इत्युक्ते रामाय हनुमता दर्शितं तद् सीतया दत्तं रत्नम्। इदानीं हृदयन्यस्तमणिस्पर्शः. So first there is Saptami Tatpurusha, Hrudaye Nyastaha. Then there is Visheshana Purvapada Karmadharaya, Hrudayanyastah cha asau manihi. Then there is Shashti Tatpurusha, Hrudayanyasta manehe sparshaha. Sparshaha ityukte alinganam samparkaha. Sprusha dhatoho ghai pratyay krutayam shabdaha siddhyati. Hrudayanyasta manehe sparshaha. Then finally there is Tritiya Tatpurusha, Hrudayanyasta manisparshena nimilitaha. Nimilitaha ityukte ananditaha, prasannaha, moditaha. So he took that pearl and took it closer to his heart, and because of the touch of that pearl, he became ecstatic, he became extremely happy. Hrudayanyasta manisparsha nimilitaha. 4 different types of Tatpurusha samasas in write one word over here. अत्र निमीलितः इति शब्दस्य विषये कश्चन अस्माभिः ज्ञेयः विषयः वर्तते। निमीलितः इत्यस्य मुख्यः अर्थः अस्ति नष्टः, क्लोज्ड, पिधत्तः, अस्तंगतः, destroyed, reduced and so on. So नेत्रे निमीलिते, the eyes were closed, something like that. परन्तु अत्र धातूनाम् अनेके अर्थाः सन्ति इति मत्वा अस्मिन् सन्दर्भे व्याख्यानैः निमीलितः इत्यस्य अर्थः आनन्दितः, प्रसन्नः जातः, मुदितः इति स्वीकृतः वर्तते। अतः हनुमतः प्राप्तः मणिः रामेण स्वस्य हृदये स्थापितः, तस्य मणेः स्पर्शेन यः आनन्दितः अभवत्. So all this comes as a visheshana to Rama. तादृशः रामः हृदयन्यस्तमणिस्पर्श निमीलितः रामः प्राप. किं प्राप? So we have not talked about that at all. किं प्राप? प्रियालिंगन निर्वृतिम. निर्वृति इत्युक्ते सुखम. He took only that pearl and took it close to his heart, परंतु प्रियायाः आलिंगनस्य यत् सुखम तत् सुखम सः तत्र प्राप्तवान्. प्रियालिंगन निर्वृतिम. प्रिया इत्युक्ते प्रीणाति सा प्रिया स्वपत्नी सीता इति अर्थः. आलिंगनम स्पर्शः संसर्गः. प्रियायाः आलिंगनम प्रियालिंगनम. निर्वृत्तिः इत्युक्ते निष्पन्नता, संपन्नता, सुखम इति अर्थः. प्रियायाः आलिंगनस्य निर्वृत्तिः, तस्मात् आलिंगनात् प्राप्तं सुखम. स्वपत्न्याः आलिंगनस्य सुखम. तत् सुखम रामः पत्न्या सह मेलनं कृत्वा न प्राप, अपितु हनुमता आनीतं रत्नं दृष्ट्वा तद् रत्नं स्वस्य हृदयस्य समीपे स्थापयित्वा प्राप्तवान् इति आशयः. And the last remaining word, अपयोधर संसर्गा. This is in the द्वितीया एकवचनम. प्रियालिंगन निर्वृतिः इत्यस्य विशेषण रूपेण कीदृशी प्रियालिंगन निर्वृतिः. So what kind of sukha, how is that sukha described? Apayodhara samsarga. He was not physically hugging Sita. The way Kalidasa puts it is, he says apayodhara. Payodhara ityukte stanaha. Payaha ityukte dugdham. Dharati saha dharaha. Ach pratyaya asti. Payasaha dharaha, the one that holds the milk. इत्युक्ते स्तनः इति अर्थः. तस्य स्तनस्य संसर्गः इत्युक्ते स्पर्शः. सो पयोधरस्य संसर्गः, स्तनस्य स्पर्शः न जातः. Everything has been negated. अपयोधर संसर्गः, अविद्यमान पयोधर संसर्गः. This all thing is सुखस्य विशेषणम. निर्वृतिः इत्युक्ते सुखम. कीदृशी निर्वृतिः?
तादृशी निर्वृतिः यत्र सीतायाः स्तनस्य साक्षात् सम्पर्कः नासीत्, परन्तु तादृशं सुखं रामः अन्वभवत्, तादृशं सुखं रामः प्राप्तवान्। अविद्यमानः पयोधर संसर्गः यस्यां, feminine because nirvruti is feminine. If it would have been sukham, you could have said yasmin, parantu atra nirvrutihi asti अविद्यमानः पयोधर संसर्गः यस्यां सा निर्वृतिः तत्सुखं यस्मिन् स्तनयोः साक्षात् संपर्कः स्पर्शः न जातः। कः अर्थः? सः प्रत्यक्षरूपेण सीतया सह न मिलितवान्, अपितु सीतया सह आलिङ्गनस्य सुखं सः रत्नस्य आलिङ्गनं कृत्वा एव प्राप्तवान् इति अत्र आशयः। अन्वयं पश्यामः। सः हृदयन्यस्तमणिस्पर्शनिमीलितः अपयोधरसंसर्गां प्रियालिङ्गननिर्वृतिं प्राप। हनुमता आनीतं रत्नं हृदये संस्थाप्य, इत्युक्ते हृदयस्य समीपे नीत्वा तस्य स्पर्शेन मुदितः जातः रामः प्रियायाः आलिङ्गनस्य तादृशं सुखं प्राप्तवान् यस्मिन् सीतायाः स्तनयोः स्पर्शः नैव जातः आसीत्। पुस्तकस्थः अर्थः: रामः तं प्रत्यभिज्ञानमणिं हृदये निधाय सीतालिङ्गनसञ्जातम् आनन्दम् अन्वभवत् इति आशयः। रघुवंशस्य 12 सर्गस्य 66तमः श्लोकः। श्रुत्वा रामः प्रियोदन्तं मेने तत्सङ्गमोत्सुकः महार्णवपरिक्षेपं लङ्कायाः परिखालघुम्। Now by finally understanding where Sita was, he got so excited that he, that is Rama, became ready to do every possible adventure so that he can go and meet Sita. पश्यामः। पदच्छेदः: श्रुत्वा रामः प्रियोदन्तं मेने तत्सङ्गम उत्सुकः महार्णवपरिक्षेपं लङ्कायाः परिखालघुम्। किं क्रियापदं? मेने। रामः मेने, रामः अमन्यत, रामा assumed, believed, agreed, accepted। मन इति धातोः लिट् लकारस्य प्रथमपुरुषैकवचनमस्ति। कीदृशः रामः? प्रियोदन्तं श्रुत्वा तत्सङ्गमोत्सुकः। प्रियोदन्त, उदन्तः इत्युक्ते वार्ता। प्रियायाः, उदन्तः प्रियायाः इत्युक्ते सीतायाः वार्ता। तम् उदन्तम् इत्युक्ते तां वार्तां श्रुत्वा तत्सङ्गमोत्सुकः। तत्सङ्गमः इत्यत्र समासः अस्ति। तस्याः सङ्गमः इत्युक्ते तया सह मेलनं। सङ्गम इत्युक्ते सङ्गः, मेलनम्, एकत्रीभवनं। तत्र तस्मिन् सङ्गमे उत्सुकः, सीतया सह मेलितुम् उत्सुकः। उत्सुकः इत्युक्ते उत्कण्ठितः, उत्कण्ठायुक्तः, उन्मनः, ईगर्। कदा? प्रियोदन्तं श्रुत्वा, प्रियायाः वार्तां नो चेत् प्रियां वार्ताम्, उभयथा अत्रापि भवितुम् अर्हति। प्रियः इत्युक्ते रुचिकरः, आनन्ददायी, प्रीणाति, तादृशीं वार्तां श्रुत्वा सः इत्युक्ते रामः सीतया सह मेलितुम् उत्सुकः अभवत्। तादृशः रामः, so there is no अभवत् as a verb over here. तादृशः रामः इति रामस्य विशेषणमस्ति। प्रियोदन्तं श्रुत्वा तत्सङ्गमोत्सुकः रामः। सः मेने, सः अमन्यत। किम अमन्यत? What did he assume? Look at what beautiful description Kalidasa gives. लङ्कायाः महार्णवपरिक्षेपं परिखालघुं मेने।
the entire ocean surrounding that Lanka, Rama assumed or Rama believed that it is just like a small ditch, small creek, which can easily be crossed. Lankayaha Maharnava Parikshepam Parikha Laghum Mene. Now that he was seeing his goal, every possible obstacle he assumed or he started believing that it is equivalent to nothing. Lankayaha ityukte Ravanasya nagaryaha Maharnava Parikshepam. Maharnavaha ityukte Mahasagaraha. Mahancha asau Arnavaha. Arnavaha ityukte Samudraha. Amarakoshe vakyam vartate. Udanvan udadhihi sindhuhu सरस्वान् सागरः अर्णवः. अर्णवः इति शब्दः कथं सिद्ध्यति? अर्णांसि, अर्ण इत्युक्ते जलबिन्दुः, अर्णांसि सन्ति अस्मिन्. अर्ण इति सकारान्त नपुंसकलिङ्गः शब्दः. अर्णः, अर्णसि, अर्णांसि. अर्णांसि इत्युक्ते जलबिन्दवः, ते सन्ति अस्मिन् इति अर्णवः इत्युक्ते महासागरः. तस्य अर्णवस्य परिक्षेपः, वेष्टनम्, आवरणं, कवरिंग, तत् महार्णव परिक्षेपः. महार्णवस्य परिक्षेपः पुल्लिङ्गे अस्ति, सागरस्य आवरणं. नो चेत्, there is another way to break this समास. महार्णवः एव परिक्षेपः, अवधारणा पूर्वपदम्. That sagara itself was the avaranam. So sagarasya avaranam iti na, sagarah eva avaranam. The sagar was itself the cover around the Lanka. So maharnavaha eva parikshepah tadrishaha maharnavaha tam maharnavam saha ityukte Ramaha parikhalaghum mene. He assumed that particular maharnava as a small ditch around a town or a small creek which can be easily crossed. Parikha. Parikha is typically that particular creek which is present around a fort or a town. So in those days, if enemies attacked, then they need to have some obstacles. Therefore, some kind of ditch was created. A circular ditch was created around, say, palace or nagari or fort. It used to be filled with either water or some poisonous material or something like that. So tadrisham kheyam parikha iti namna jnayate. Tat maharnava parikshepam Ramaha parikha laghum ityukte parikha sadrisham laghum manye. Yatha parikha लघ्वी वर्तते तथैव तं महार्णवम् अपि रामः अयं लघुः अस्ति तरीतुं सरलः अस्ति इति सः मेने. लङ्कां परितः विद्यमानं महासागरं रामः अयं परिखासदृशः लघुः अस्ति तरीतुं सरलः अस्ति इति अमन्यत इति अत्र आशयः. अन्वयं पश्यामः. प्रियोदन्तं श्रुत्वा तत्सङ्गमोत्सुकः रामः लङ्कायाः महार्णवपरिक्षेपं परिखालघुं मेने. सीतायाः विषये वार्तां श्रुत्वा तया सह मेलितुम् उत्सुकः रामः लङ्कां परितः विद्यमानं महासागरं खेयसदृशं तरीतुं सरलम् अमन्यत. रामः सीतावृत्तान्तं श्रुत्वा तत्सङ्गमे त्वरमाणः लङ्कां परितः स्थितं महार्णवं दुर्गवेष्टनम् इव अल्पं मत्वा तरितुम् उद्युक्तः अभवत्. तरितुं, तरीतुम् उभयथा प्रयोगः अस्ति. You can use दीर्घस्व, you can also use दीर्घ. अल्पं मत्वा तरितुम् उद्युक्तः अभवत् इति आशयः.